प्रिय छात्राः, अद्य वयं महाकवि भवभूतिप्रणीतम् उत्तररामचरितं नाम नाटकं पठिष्यामः। संस्कृतजगति महाकवेः भवभूतेः विशिष्टं स्थानं वर्तते। वयं जानीमो यत् दृश्यश्रव्यत्वभेदेन काव्यं द्विधा भवति। काव्यमेव जगति श्रान्तक्लान्तमानवान् आनन्दयितुं क्षमं किल। दृश्यजगतः अपेक्षया भावजगतः सृष्टौ कवेर्नैपुण्यं भवति। काव्यरसास्वादनतत्परेभ्यस्तु क्षुधा धारापि न रोचते। अस्तु, किमधिकम्। काव्येषु नाटकं रम्यम् इति कालिदासोक्तिरपि सुप्रसिद्धा एव। काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला, तत्रापि च चतुर्थोऽङ्कः, तत्र श्लोकचतुष्टयम्। अतः अद्य वयम् उत्तररामचरितस्य प्रथमाङ्कस्य अध्ययनं करिष्यामः। तत्र उत्तररामचरितस्य प्रथमाङ्के प्रथमभागे च ये अस्माकं पाठनीयाः बिन्दवः सन्ति ते सन्ति नाटकस्य तत्त्वानि, उत्तररामचरितं प्रथमोऽङ्कः, अयोनिजायाः अग्निपरीक्षा, सीतारामयोः संवादः, ऋषीणां वाक्, उत्पत्तिपरिपूता सीता, चित्रदर्शनं, पूर्वस्मरणं, सुवर्णमृगप्रसङ्गः, हनुमतो वर्णनं, माल्यवान् वर्णनं चेति। अथ परिचयः। काव्यं दृश्यं श्रव्यं चेति द्विधा, अर्थात् किमपि काव्यं स्यात् तद् दृश्यकाव्यं श्रव्यकाव्यं च इति रूपेण द्विविधं भवति। तत्र आचार्येण विश्वनाथेन साहित्यदर्पणे उक्तमस्ति, दृश्यश्रव्यत्वभेदेन पुनः काव्यं द्विधा मतं, दृश्यं तत्राभिनेयं तत् रूपारोपात्तु रूपकम्। अर्थात् दृश्यकाव्य श्रव्यकाव्य इति भेदेन काव्यं पुनः द्विधा भवति। द्विधा मन्यते विद्वद्भिः आचार्यैः। तत्र वदति दृश्यम् अभिनेयं तत्। यद् दृश्यकाव्यं भवति तद् अभिनेयम्, अर्थात् तस्य काव्यस्य अभिनयः कर्तुं शक्यते। किमर्थं? तत्तु रूपारोपात् रूपकम् इति। नाटकस्य 10 भेदाः भवन्ति, तेषाम् अग्रे वर्णनम् आयास्यति। तत्र कस्यचित् जनस्य नटे आरोपः क्रियते, तस्मात् रूपारोपात्तु तद् रूपकम् उच्यते। एवं रूपकं 10 विधं भवति। आचार्यविश्वनाथेन तु 18 उपरूपकाण्यपि गणितानि सन्ति। पूर्वं तावत् अत्र रूपकस्य 10 भेदानां चर्चां कुर्मः। नाटकं सप्रकरणं, भाणः प्रहसनं डिमः, व्यायोगः समवकारश्च, वीथ्यङ्केहा मृगा इति। एतानि नाटकस्य 10 रूपाणि उद्धृतानि सन्ति आचार्यैः। अत्र 18 उपरूपकाणि गणितानि विश्वनाथेन इति तेषां नामानि अत्र, यथा नाटिका, त्रोटकं, गोष्ठी, सट्टकं, नाट्यरासकं, प्रस्थानम्, अल्लाप्यं, काव्यं, प्रेङ्खणं, रासकं, संलापकं, श्रीगदितं, शिल्पकं, विलासिका, दुर्मल्लिका, प्रकरणी, हृल्लीसः, भाणिका चेति। एवं अत्र नाटकस्य यानि प्रमुखतत्त्वानि भवन्ति तेषां विषये विचारयामः। नाटके पञ्चसन्धीनां समन्वयः स्यात्। यत्किमपि नाटकम् अस्ति 10 रूपकेषु परिगणितं, तत्र पञ्चसन्धयः स्युः। कथावृत्तं वा प्रसिद्धं स्यात्। कस्यचिदपि नाटकस्य या कथा अस्ति अथवा यद् वृत्तं
यस्य कस्यापि राज्ञः जनस्य विशिष्टजनस्य वा तत् प्रसिद्धं स्यात्। अप्रसिद्धं वृत्तम् अप्रसिद्धा कथा नाटकेषु न प्रयोक्तव्या इति विदुषां मतम्। अपि च नाटके अङ्कानाम् अपि निर्धारणं करणीयं। निश्चितसङ्ख्या भवति, अर्थात् न्यूनातिन्यूनं कस्मिंश्चित् नाटके 5 अङ्काः भवेयुः, अधिकाधिकाश्च 10 अङ्काः भवितुम् अर्हन्ति इति आचार्याणां मतम्। नाटके 5 तत्त्वानि भवन्ति। तानि 5 तत्त्वानि तत्र वस्तु, पात्रं, रसः, अभिनयः, वृत्तिश्च इति। नाटकं रङ्गमञ्चे सम्यक् रूपेण अभिनेतुं तत्तु 5 अवस्थासु विभक्तं वर्तते। तासां साहाय्यार्थं 5 अर्थप्रकृतयो भवन्ति। अवस्था अर्थप्रकृत्योः मेलनाय 5 सन्धयो भवन्ति। अर्थात् एवं वक्तुं शक्यते यत् कस्यचिदपि नाटकस्य रङ्गमञ्चे सम्यक् रूपेण अभिनयं कर्तुं तत्र तस्य नाटकस्य 5 अवस्थासु विभाजनं परमावश्यकं। तत्र च तेषां 5 अवस्थानां साहाय्यार्थम् अर्थप्रकृतयः, अथ च अवस्थाः, अथ च सन्धयः। येषाम् अग्रे अत्र एकं चित्रम् अस्माभिः प्रस्तुतम् अस्ति। अर्थप्रकृतिः, कार्यावस्थाः, सन्धिः। तत्र बीजम्, अर्थप्रकृतिः बीजं, तस्य कार्यावस्था आरम्भः, अर्थात् नाटकस्य आरम्भः तत्र भवति। सन्धिः मुखसन्धिः। बिन्दुः अर्थप्रकृतिः, तत्र प्रयत्नः। प्रयत्नः अर्थात् नाटके यस्य वर्णनं क्रियते तस्य कृते वयं तत्र प्रयत्नं कुर्मः। प्रतिमुखसन्धिः अत्र भवति। पताका इति अर्थप्रकृतिः, तत्र प्राप्त्याशा। नाटकस्य यदुद्देश्यं तत्र ये नटाः सन्ति येषां द्वारा यस्य कस्यापि विषयवस्तुनः अस्माभिः वर्णनं क्रियते तस्य उद्देश्यस्य प्राप्तेः आशा अत्र वर्णिता भवति। तस्य तत्र सन्धिः अस्ति गर्भः। प्रकरी इति अर्थप्रकृतौ नियताप्तिः इति कार्यावस्था, अथ च विमर्शः इति सन्धिः। कार्यम् इति अर्थप्रकृतौ फलागमः। नाटकस्य यत् फलमस्ति तस्य फलस्य प्राप्तिः जाता न वा इति तत्र निर्वहणम् इति नामकं सन्धिः भवति। अग्रे उत्तररामचरितम्। अत्र उत्तररामचरितस्य प्रणेता वयं सर्वे जानीमः एव, महाकविः भवभूतिः। तत्र 7 अङ्काः सन्ति, किन्तु अस्माकं पाठ्यक्रमे केवलं 3 अङ्काः एव निर्धारिताः सन्ति। महाकवेः भवभूतेः अन्याः रचनाः, मालतीमाधवम् एकं नाटकमस्ति, अत्र 10 अङ्काः सन्ति। महावीरचरितञ्च, अस्मिन् 7 अङ्काः सन्ति। अत्र उत्तररामचरिते आहत्य 31 पात्राणि सन्ति। तेषु 31 पात्रेषु पुरुषपात्राणि महिलापात्राणि च सन्ति। अत्र पुरुषपात्राणि 29, स्त्रीपात्राणि च 12 संख्याकाः सन्ति। अत्र अस्मिन् नाटके यः प्रधानो रसः अस्ति सः करुणः। अन्येषु नाटकेषु यद्यपि वीररसस्य शृङ्गाररसस्य च प्राधान्यं भवेद् इत्यपि आचार्याणां मतं, किन्तु महाकविना भवभूतिना करुणरसः प्राधान्येन अङ्गीकृतः इत्यपि अस्य उत्तररामचरितस्य वैशिष्ट्यम् एव प्रतिपादयति। अस्य नायकः श्रीरामः, धीरोदात्तः नायकः अस्ति दिव्यादिव्यश्च, नायिका सीता। एतत् सर्वमपि वयं जानीमः एव। अथ प्रथमोऽङ्कः। प्रथम अङ्कस्य नामकरणं कृतमस्ति महाकविना चित्रदर्शनं। प्रथमोऽङ्कः चित्रदर्शनं नाम। ग्रन्थारम्भे, ग्रन्थमध्ये, ग्रन्थान्ते च मङ्गलम् आचरेत् इति शिष्टाचारः। वयं सर्वेपि जानीमः, कस्यापि शुभकर्मणः, शुभकार्यस्य प्रारम्भे वयं देवं नत्वा तस्य कार्यस्य आरम्भं कुर्मः। अत्र तथैव अत्रापि महाकविः भवभूतिः भगवतीं वाग्देवीं स्मरति। मङ्गलाचरणं त्रिविधं भवति। तत्र नमस्कारात्मकम्, आशीर्वादात्मकं, वस्तुनिर्देशात्मकं च। अत्र
नमस्कारात्मकं मङ्गलाचरणं प्रयुक्तम् अस्ति। यथा इदं कविभ्यः पूर्वेभ्यो नमो वाकं प्रशास्महे वन्दे महि च तां वाचम् अमृतामात्मनः कलाम्। कविः कथयति पूर्वेभ्यः कविभ्यः अर्थात वाल्मीकि व्यासादिभ्यः कविभ्यः ये पुरातनाः कवयः सन्ति, आदिकवयः सन्ति, सर्वप्रथमाः ये कवयः तेभ्यः नमो वाकं। नमो वाकः इति शब्दस्य द्वितीयायाम् एकवचने नमो वाकम् अर्थात नमो वचनम् अर्थात नमस्कारात्मकं वचनं नमस्कारात्मक वचांसि च प्रशास्महे वयं श्रद्धया प्रेम्णा च समर्पयामः कविभ्यः इति। अपि च आत्मनः स्वस्य अमृतां तां वाचम् आत्मनः कलाम् अस्माकं सर्वेषामपि आत्मनि या सन्निहिता अस्ति तां तादृशीं वाचम् अमृताम् अमृतस्वरूपिणीं वाग्देवीं भगवतीं वाग्देवीं वन्दे महि नमस्करोमि इति। एवम् इत्थं मङ्गलाचरणेन उत्तररामचरितनाटकस्य आरम्भो भवति। तत्र सूत्रधारः वयं जानीमः एव, यस्य कस्यापि नाटकस्य आरम्भे सूत्रधारः समायाति, नान्द्यन्ते सूत्रधारः। एवं प्रकारेण भवभूतेः पदवाक्यप्रमाणज्ञतां ज्ञापयन् वदति यत् यं ब्रह्माण्डमियं देवी वाग्वश्येवानुवर्तते उत्तरं रामचरितं तत्प्रणीतं प्रयोक्ष्यते। अर्थात यम ब्रह्मांडम अर्थात ब्रह्मांडम एकं तु ब्रह्मणः कृते, यह ब्रह्मा विष्णु महेशादयः त्रयः देवाः प्रसिद्धाः, तेषु प्रथमः यः चतुर्मुखः ब्रह्मा तस्य कृतेपि अस्य शब्दस्य प्रयोगः क्रियते। परन्तु अत्र ब्रह्मं जानाति इति ब्राह्मणः यः पदवाक्यप्रमाणज्ञः भवभूतिः, सः तं भवभूतिं या देवी वाग्वस्य इव अनुवर्तते अर्थात तस्य वाण्याः वशीभूता या वाग्देवी तस्य वशीभूता अस्ति। अतः तस्य भवभूति द्वारा प्रणीतस्य उत्तररामचरितं नाम नाटकस्य अत्र अभिनयः करिष्यते नटैः इति सूत्रधारेण संकेतः कृतः। सूत्रधारो वदति यत् गौतमविश्वामित्रादयो महर्षयः जनकादयः राजर्षयश्च स्वगृहान् प्रेषिताः। विभाण्डकसुतः ऋष्यशृङ्गः शान्तां परिणीतवान्। शान्ता इति जनकस्य पुत्री, यथा राम लक्ष्मण भरत शत्रुघ्नादयः चत्वारः पुत्राः, तस्यैव राज्ञः एषा पुत्री शान्ता इति तस्याः नाम। तां ऋष्यशृङ्गः परिणीतवान्, तया सह विवाहं कृतवान् इति आशयः। तस्यैव यज्ञे भागं गृहीतुं कठोरगर्भाम् अपि जानकीं विमुच्य गुरुजनस्तत्र गतः। अर्थात विभाण्डकसुतस्य ऋष्यशृङ्गस्य यज्ञे भागं गृहीतुं सर्वे गतवन्तः। सीता गर्भवती आसीत् इति कारणतः तां तत्र न नीतवन्तः। तो ज्येष्ठाः गुरुजनस्तत्र गतः अर्थात ये ज्येष्ठाः जनाः आसन् ते सर्वे तत्र गताः इति भावः। अग्रे अयोनिजायाः अग्निपरीक्षा। अयोनिजा अर्थात सामान्यमानवाः यथा जन्म प्राप्नुवन्ति तथा यया जन्म न प्राप्तं सा अयोनिजा इति। अर्थात सीता पृथिव्याः समुद्भूता इति कारणतः अयोनिजा इति शब्दस्य प्रयोगः तस्याः कृते कृतः अस्ति। अग्रे कथयति सर्वथा व्यवहर्तव्यं कुतो ह्यवचनीयता यथा स्त्रीणां तथा वाचां साधुत्वे दुर्जनो जनः। सः कथयति सर्वथा यथा भवान् चिन्तयति तथा व्यवहारः करणीयः। कुतः हि अवचनीयता। अवचनीयता कुतः अर्थात किं नास्ति वक्तव्यम्, अर्थात सर्वमेव वक्तव्यं, किं नास्ति अवक्तव्यम् इति। जनानां यः व्यवहारः अस्ति भवन्तः यथा कथञ्चिदपि
साधुतां प्रदर्शयन्तु, किन्तु ये छिद्रान्वेषणः जनाः भवन्ति ते सर्वदैव छिद्राणाम् अन्वेषणं कुर्वन्ति इति भावः। कथयति यथा स्त्रीणां चरित्रस्य विषये जनानां भिन्ना मतिः भवति, तद्वदेव तथा वाचां तो वाण्याः विषये अपि तथैव जनानां विचारः भवति। तो साधुत्वे दुर्जनो जनः, स्त्रियाः साधुत्वविषये तथा च वाचः साधुत्वविषये तु जनः दुर्जनः एव इति बहुभूतिना अत्र एकं महत्वपूर्णं तथ्यं प्रकाशितम् अस्ति। नटः अतिदुर्जनः इति वक्तव्यम्, अतिदुर्जनः अस्ति इति वक्तव्यं वा? सः वदति देव्यामपि हि वैदेह्यां सापवादो यतो जनः रक्षो ग्रहस्थितिर्मूलम् अग्निशुद्धौ त्वनिश्चयः। नटः कथयति देव्यां वैदेह्याम् अर्थात सीतायां जनः लोकस्य ये जनः सन्ति ते सर्वेपि सापवादाः अर्थात अपवादधारिणः सन्ति। यतो हि रक्षो ग्रहस्थितिर्मूलम्, रक्षो अर्थात राक्षसानां गृहे सीता स्थिता तत्र लङ्कापुर्याम् इति कारणतः अग्निशुद्धौ तु अनिश्चयः, अनन्तरम् अग्निना शुद्धीकृता सीता अपि जनैः नाङ्गीकृता, तत्रापि अपवादः अवशिष्टः इति कथनस्य अभिप्रायः। एवं सूत्रधारो वदति यदि उपर्युक्तां जानकी सम्बन्धां किंवदन्तीं राजा ज्ञास्यति तर्हि महान् अनर्थः स्यात् इति। एवं अत्र अस्य नाटकस्य प्रथम अंकस्य प्रस्तावना संपन्ना भवति। तदनन्तरं सीतारामयोः संवादः वर्णितः अस्ति। तत्र रामः कथयति देवी समाश्वसिः, गुरवो न शक्नुवन्ति विहातुमस्मान्, अर्थात हे देवी सीते आश्वस्था भव, ज्येष्ठाः अस्मान् त्यक्तुं न शक्नुवन्ति ते नूनम् आगमिष्यन्ति इति भावः। सीता जानामि, किन्तु संतापकारिणो बन्धुजन विप्रयोगा भवन्ति। देव अहं जानामि, किन्तु ये अस्माकं बन्धुजनाः सन्ति तेषां विप्रयोगाः अर्थात तैः अस्माकं यः वियोगः, ते वियोगाः संतापकारिणः दुःखदायकाः भवन्ति। अत्रान्तरे प्रविशति अष्टावक्रः। सीतारामौ तं प्रणम्य शान्तायाः तत्परिवारस्य कुशलं पृच्छतः। अस्माकं शान्ता कीदृशी अस्ति, स्वस्था न वा इति एवं प्रकारेण अष्टावक्रं पृच्छतः। अष्टावक्रो वदति भगवान् वसिष्ठः भवतीम् इदम् आह, यद् भगवान् वसिष्ठः भवतीं सीताम् इत्थं वदति स्म यद् भवत्या चिन्ता न करणीया। विश्वम्भरा भगवती भवतीमसूत, राजा प्रजापति समो जनकः पिता ते, तेषां वधूस्त्वमसि नन्दिनी पार्थिवानां, येषां कुलेषु सविता च गुरुर्वयं च। एवं भगवान वशिष्ठः सीतां वदति यत् विश्वम्भरा धरा धरित्री धरणी रत्नगर्भा पृथिवी सा भगवती भवतीं सीताम् असूतवती, राजा प्रजापति समः, प्रजापतिः अर्थात इंद्रः, इंद्रतुल्यः राजा ते पिता जनकः ते पिता कीदृशः इंद्रतुल्यः अस्ति। तेषां वधू त्वमसि, हे नंदिनी हे सीते, तेषां पार्थिवानां तेषां राज्ञां त्वं वधू असि, येषां कुलेषु सविता अर्थात भगवान सूर्यः, यतोहि एते रघुवंशः सूर्यवंशिनः एते राजानः, तेषां राज्ञां कुलेषु त्वं येषां राज्ञां कुलेषु सविता अस्ति, अथ च मादृशाः वशिष्ठ सदृशाः गुरवः सन्ति, अहं गुरुः अस्मि, अतः भवती तु विशिष्टा। अनन्तरं ऋषीणां वाक्, कीदृशी वाणी भवति ऋषीणाम् आचार्याणां तद्विषये रामः वदति अनुगृहीताः स्मः भगवता वशिष्ठेन
अस्माकं कृते आशीर्वादस्वरूप वचांसि सम्प्रेषितानि तदर्थं वयम् अनुगृहीताः स्मः। सः कार्तज्ञताम् आविष्करोति। कथयति तेषां विषये लौकिकानां हि साधूनाम् अर्थं वागनुवर्तते ऋषीणां पुनराद्यानां वाचमर्थो नुधावति। लौकिकानां साधूनां वाक् अर्थम अनुवर्तते इत्यन्वयः। आद्यानां ऋषीणां पुनः वाचम अर्थः अनुधावति। अर्थात ये लौकिकाः साधवः भवन्ति तेषां या वाणी या वाक् अस्ति, वाक् वाचौ वाचः वाचं वाचौ वाचः एवं प्रकारेण वाक् शब्दस्य रूपाणि प्रचलेयुः। तत्र लौकिकाः साधवः सन्ति, तेषां वाक् अर्थम् अनुवर्तते। कस्य अर्थम्? अर्थात ये अस्माकं चत्वारो वेदाः सन्ति, उपनिषदः, अर्थात यद् पूर्वं रचितं साहित्यं वाङ्मयं च तस्य अर्थस्य अनुगमनं कुर्वन्ति, तदनुसारं ते वदन्ति। किन्तु आद्यानां ऋषीणां, ये आद्याः ऋषयः सन्ति, वाल्मीकि आदयः अन्ये च ये ऋषयः सन्ति, तेषां वसिष्ठादीनां ऋषीणां वाणीम् अर्थः आगच्छति। अर्थात तेषां वाणी तु अर्थः अनुगमनं करोति तेषां वाण्याः। वाचम् अर्थः अनुधावति, तेषां वाचः अनुगमनं करोति अर्थः। ते यद्वदेयुः तदेव सत्यम्, अतएव उच्यते आर्षवाक्यं ऋषिवाक्यम् आप्तवाक्यम् इति। गर्भावस्थायाम् अस्याः या कापि इच्छा स्यात् सा पूर्णीया इति इत्यपि सन्देशः प्रेषितः अस्ति। सीता गर्भवती अस्ति, तस्याः गर्भावस्थायां या कापि भोजनस्य पानस्य इच्छा भवति सा इच्छा पूर्णीया। तदा रामः वदति क्रियते यद् एषा कथयति, अस्माभिः तदेव क्रियते यद् एषा सीता कथयति। सा गर्भवती इति कारणतः यज्ञे नैव नीता, रामोऽपि राज्यानुरञ्जनाय अत्रैव भवतु इति वसिष्ठोक्तिः। रामः अत्र किमर्थं परित्यक्तः इति कारणतः सः राज्यस्य अनुरञ्जनाय, राज्यस्य परिपालनाय। तदा रामो वदति, किं वदति? स्नेहं दयां च सौख्यं च यदि वा जानकीमपि आराधनाय लोकस्य मुञ्चतो नास्ति मे व्यथा। स वदति स्नेहं मैत्रीं दयां च सौख्यं च, सौख्यं मैत्री मित्रता, दया स्नेहः मैत्री सख्यस्य भावः सौख्यं, सौख्यम् एतादृशाः राजानः तस्मिन् काले बभूवुः इति महतः प्रमोदस्य विषयः। साम्प्रतिकाः राजानः कीदृशाः सन्ति इति वयं सर्वेपि जानीमः, तद्विषये अहं न गच्छामि। किन्तु अत्र आचार्येण भवभूतिना भगवतः रामस्य द्वारेण यत्किमपि वर्णितं कथितं लिखितं तद् नूनमेव अनुकरणीयम् एव प्रतिभाति, अद्यापि प्रासङ्गिकम् एव। रामः कथयति सीतां स्वकीयां धर्मपत्नीं दयां स्नेहं ये अस्माकं मित्राणि सन्ति तान् सर्वान् अपि लोकस्य आराधनाय यदि अहं त्यजामि तर्हि अपि मम व्यथा अर्थात दुःखं नास्ति, अहं दुःखं न अनुभविष्यामि इति भावः। उत्पत्ति परिपूता सीता, सीतायाः या उत्पत्तिः सा पृथिव्याः जाता इति वयं सर्वेपि जानीमः एव। राजा जनकः अनावृष्टिकारणतः सुवर्णस्य हलेन क्षेत्रं कर्षति, हलं स्वीकृत्य। तो तदनन्तरं ततः भूमेः गर्भात् सीतायाः उत्पत्तिः भवति। तदनन्तरं लक्ष्मणः प्रविशति। रामो वदति यत् जानासि दुर्मनायमानां देवीं विनोदयितुं। तदा सः चित्रपटं प्रदर्शयन् वदति पश्येदं चित्रं यावद् आर्यायाः हुतासने विशुद्धिः तावद् लिखितम्। अत्र लक्ष्मणः रामं वदति भो भ्रातः इदं चित्रं पश्य, अस्मिन् चित्रे यावत् मम आर्यायाः अर्थात सीतायाः हुतासने विशुद्धिः, अग्नौ विशुद्धिः भवति तावद्
सर्वाण्यपि चित्राणि अत्र लिखितानि सन्ति। यथा अद्य वयं छायाचित्राणि कस्यापि कार्यक्रमस्य निर्माय अन्यान् प्रदर्शयामः, तद्वदेव तद् लिखितं। तदा रामो वदति शान्तं पापं शान्तं पापम्, अर्थात् हा अधिक एतत् किम् उक्तं भवता, उत्पत्तिपरिपूतायाः किमस्याः पावनान्तरैः तीर्थोदकं च वह्निश्च नान्यतः शुद्धिमर्हतः। रामः कथयति एवं न वक्तव्यम्, उत्पत्तिपरिपूतायाः किमस्याः पावनान्तरैः, यस्याः उत्पत्तितः एव या पूता अस्ति, पवित्रा अस्ति, तस्याः अनन्तरम् अन्यैः पावन सामग्रीभिः किं कार्यं, किमपि प्रयोजनं नास्ति। यतोहि तीर्थोदकं, कस्यचिदपि तीर्थस्य उदकं जलं सलिलं वारि नीरम् इत्यादि पयः उदकस्य पर्यायवाची शब्दाः सन्ति। तीर्थस्य उदकं जलम् अथ च वह्निः अर्थात् अग्निः अन्यतः शुद्धिं न अर्हतः। एते तु प्रारम्भतः एव शुद्धाः भवन्ति इति कथनस्य आशयः। चित्रदर्शनं, तस्य चित्रस्य दर्शनं कुर्वन्ति। सीता रामलक्ष्मणाश्च चित्रं पश्यन्ति। मिलित्वा लक्ष्मणः आर्ये पश्यतु सम्बन्धिनो वसिष्ठादीन् एष तातस्तवार्चति। लक्ष्मणः कथयति सीतां, सम्बन्धिनः ये वसिष्ठविश्वामित्रादयः सम्बन्धिनः सन्ति, तान् एषः भवत्याः तातः अर्चति। अस्मिन् चित्रे तथा चित्रितमस्ति, उल्लिखितमस्ति इति संकेतयन् कथयति। एवं प्रकारेण ते सानन्दं सहर्षं चित्रं पश्यन्तः परस्परं वार्तालापं कुर्वन्ति। लक्ष्मणो वदति चित्रं दर्शयन्, एते वयम् अयोध्यां प्राप्ताः। तत्र अयोध्या प्राप्तेः चित्रं स्यात्, तत् चित्रं प्रदर्शयन् लक्ष्मणः वदति एते इदानीं वयम् अयोध्यां सम्प्राप्ताः स्मः। रामो वदति स्मरामि, नूनं स्मरामि। तत्र अग्रे एषा सूक्तिः, ते हि नो दिवसा गताः इति सूक्तिः सुप्रसिद्धा एव। जीवत्सुतातपादेषु नवेदार परिग्रहे मातृभिश्चिन्त्यमानानां ते हि नो दिवसा गताः। रामः कथयति, अहं जानामि, स्मरामि, यदा वयम् अयोध्यां गताः तदा अस्माकं पाणिग्रहणसंस्कारः अपि जातः आसीत्। तु जीवत्सु तातपादेषु, राज्ञः दशरथस्य जीविते सति, तातपादेषु पितृचरणेषु, पितृचरणानां जीविते सति, नवेदार परिग्रहे, नूतने पाणिग्रहणसंस्कारे, नूतनपाणिग्रहणसंस्कारानन्तरं जनाः यथा इतस्ततः भ्रमितुं गच्छन्ति, तादृशीं स्थितिं सः स्मरति। मातृभिश्चिन्त्यमानानाम्, अस्माकं समग्रामपि भोजनस्य, आवासस्य, अन्येषामपि स्वास्थ्यादीनां चिन्तां मातरः कुर्वन्ति। तो मातृभिश्चिन्त्यमानानाम्, अस्माकं मातृभिश्चिन्त्यमानानां ते दिवसाः गताः। नः नो अस्माकं, नः अर्थात् अस्माकं ते दिवसाः, तानि दिनानि गतानि। इदानीं तथा नास्ति, यतोहि पितृपादाः इदानीं न सन्ति इति भावः। रामः पूर्वस्य स्मरणं कुर्वन् चित्रं दर्शयन् सीतां वदति, हे सुतनु, हे सुगात्रि, किं त्वं तानि दिनानि स्मरसि, किं त्वया तानि दिनानि स्मर्यन्ते। तदा सः श्लोकद्वारा तस्य वर्णनं करोति। स्मरसि सुतनु तस्मिन् पर्वते लक्ष्मणेन प्रतिविहत सपर्या सुस्थयोस्तान्यहानि। स्मरसि सरसनीरां तत्र गोदावरीं वा, स्मरसि च तदुपान्ते श्वावयोर्वर्तनानि। हे सीते, तस्मिन् पर्वते लक्ष्मणेन प्रतिविहित सपर्या, अस्माकं या सेवा कृता, तस्मिन् पर्वते यदा वयं वनवासकाले गताः आस्म, तो तत्र लक्ष्मणेन आवयोः या सपर्या सेवा श्रद्धया कृता, किं तां सेवां स्मरसि, अथ च तानि अहानि, अहः अहनि अहानि,
इति दिनानि, अहानि अर्थात दिनानि। स्मरसि सरसनीरां तत्र गोदावरीं वा, सरसनीरां गोदावरीं वा तत्र स्मरसि। तस्मिन्नेव काले गोदावरी नद्याः अपि प्रसङ्गः, तां गोदावरीं नदीं स्मरसि वा? नूनं स्मरसि। अथ च अन्ते स्मरसि च तदुपान्तेषु आवयोर्वर्तनानि, आवयोः आलिङ्गनानि मधुरवार्तालापाः ये सञ्जाताः मधुर मृदुलवचनानि। तदुपान्ते गोदावर्याः तटे, गोदावर्याः कूले अस्माभिः उपविश्य यः वार्तालापः कृतः, यानि मधुरवचनानि तत्र उक्तानि तानि स्मरसि। एवं प्रकारेण चित्रं दर्शयन् रामः सीतां पृच्छति। अनन्तरं सुवर्णमृगप्रसङ्गः वर्णितः अस्ति आचार्येण भवभूतिना। तत्र अग्रे अस्ति, सीता यथा तथा भवतु दुर्जनो असुखम् उत्पादयति। अर्थात यः दुर्जनः भवति सः तु असुखम् अर्थात दुःखम् एव ददाति इति। लक्ष्मणः कथयति, अथेदं रक्षोभिः कनकहरिणच्छद्मविधिना तथा वृत्तं पापर्व्यथयति यथा क्षालितमपि जनस्थाने शून्ये विकलकर्णैश्चार्यचरिते रपि ग्रावारोदित्यपि दलति वज्रस्य हृदयम्। अर्थात रक्षोभिः राक्षसैः कनक सुवर्ण प्रसंगेन तत्र छलेन सीतायाः हरणं कृतं, तेन यथा कस्यापि जनस्य हृदयं नूनमेव व्यथां प्राप्नोति, दुःखं प्राप्नोति। जनस्थाने शून्ये अर्थात वने रामेण यत् करुणक्रन्दनं कृतं तेन ग्रावारोदिति प्रस्तरस्य पाषाणस्य अपि हृदयं द्रवीभूतं भवति, वज्रस्य च हृदयं दलति अर्थात कोमलं भवति। तो जनानां तु का कथा। एवं प्रकारेण अग्रे हनुमतो वर्णनं। हनुमतः अपि तत्र विशिष्टं कार्यमस्ति रामायणे रामचरिते च। एवं प्रकारेण चित्रं पश्यन्तः दण्डकारण्यं पंपासरः मतंगस्य आश्रमं पश्यन्ति। रामः सीतां बोधयति च, अयं हि दिष्ट्या सोऽयं महाबाहुरञ्जनानन्दवर्धनः यस्य वीर्येण कृतिनो वयं च भुवनानि च। हे देवी, अयम् अंजनायाः आनन्दवर्धनः। अंजनायाः अर्थात तस्य हनुमतः मातुः नाम अंजना, तस्याः आनन्दं यः वर्धयति सः आनन्दवर्धनः। तो सः महाबाहुः, महान् च बाहु यस्य सः महाबाहुः। तो एषः महावीरः हनुमान् यस्य वीर्येण पराक्रमेण वयं च कृतकृत्याः भुवनानि च, भुवनानि जगन्ति, जगति जगन्ति। चित्रे माल्यवान पर्वत दर्शनम्। अग्रे सीता लक्ष्मणं पृच्छति, वत्स किमिदं? तदा लक्ष्मणः कथयति, लक्ष्मणो वदति, रामः मध्ये तम् अपवार्य। नहीं विरम विरम, अतः परं श्रोतुं न शक्नोमि। अर्थात तत्र सीतायाः अग्निशुद्धि विषयकं चित्रं वर्णितम् अस्ति, तद् लक्ष्मणः प्रदर्शयितुम् इच्छति स्म, किन्तु रामः मध्ये एव तम् अपवारितवान्। प्रत्यावृत्तः पुनरिव समे जानकी विप्रयोगः। अत्र शिखरणीवृत्तं। रामः कथयति, अनेन चित्रेण मम मनसि पुनः जानकी विप्रयोगः अर्थात जानकी संबंधी यः वियोगः, तस्य वियोगस्य अहं स्मरणं करोमि, अतः तद् भवान् मा दर्शयतु इति। एवं प्रकारेण अत्र आचार्येण भवभूतिना प्रथमाङ्के सीतारामयोः तत्र चित्रदर्शनमाध्यमेन पूर्ववृत्तानां विवरणानां सम्यक् चित्रणं कृतमस्ति। अतः अग्रे चित्रदर्शनेन उत्पन्नमनोरथा सीता गङ्गायाम् अवगाहनम् इच्छति। तत्सर्वमपि वृत्तान्तं वयम् अग्रिमे द्वितीये भागे पठिष्यामः।